श्रीगुरुभ्यो नमः हरिः ओम् आगमार्थं तु देवानाङ्गमनार्थं सुरक्षतां गुरुघण्टारवन्नित्यं देवताह्वानलाञ्छम् एष रक्षो हर श्रीमान्तरवासविनाशनः अनेन घण्टामभ्यर्थवारजेत्तामरोहरं देहो देवालयः प्रोक्तो जीवो देवसदाशिवः विजयज्ञाननिर्माल्यं सोऽहं भावेन पुटरेत उत्तप्तोदनकाञ्चनेन रचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फाटिकवित्तिका विलसते स्तम्भैश्च हैवैषवैः द्वारैश्चामररत्तराजघटिते शोभामही पण्डितैः तत्रान्यैरविचित्रशङ्खधवलैः प्रोद्भासितैः स्वस्तिकैः मुक्ताजालविलम्ब्रमण्टवयुधैश्च सोपानकैः नानारत्नविमलेश्चकलशैरत्चन्द्रोभावकम् माणिक्योज्ज्वलदीपदीप्तरजते लक्ष्मीविलासात्मनं ध्यायेन्मण्टपवर्तनेषु कलशैः एवविधं साधकः मण्टपं ध्यात्वा द्वारपालकपूजां करिष्ये। ओम पूर्वद्वारे द्वारश्रीमहाधात्रैर्वविधात्रैर्वः दक्षिणद्वारे द्वारश्रीनिवास चण्डानवः प्रचण्डानवः पश्चिमद्वारे द्वारश्रीनिवास जजानवः विजयानवः उत्तरद्वारे द्वारश्रीनिवास शङ्खनिधजैर्नमः पुष्पनिधजैर्नमः द्वारपालकपूजां समर्पयामि। ओम ह्रीं परमात्माद्यशैरगुरुपारम्यक्रमेण स्वगुरुपादाम्बुजं यावत्तावत् प्रणौमि आसमन्द्रस्य पृथिव्याः मेरुपृष्ठऋषिः सुतरं छन्दः कूर्मोरेवता आधारशक्तिवराधराय नमः प्रत्युत्वया धृता लोका देवित्वमष्टुनाधृता पंचधा रजमान देवी पवित्रं गुरुटासनं कूर्मासनाय नमः अपसर्पन्दे भूता ये भूता भूमि संस्थिताः ये भूता विघ्नकर्तारस्तेरशन्द्रवाचिना तीक्ष्णतमष्ट्रमहाकाया कल्पान्ततहनोपमा भैरवाय नमस्तुभ्यमनुज्ञां धातुमर्हसि अपक्रामन्त भूताद्या सर्वे ते भूमिभारकाः सर्वेषां विरोधेन ब्रह्मकर्म समारभे। ओम क्षं रं लं यं अस्त्राय फल ओम गुंगुरुभ्यो नमः गणपतये नमः दुर्गाजीर्माक्षं क्षेत्रपालामसं सरस्वती नमः पं परमात्मने नमः प्रणवस्य परब्रह्म ऋषिः दैवी गायत्री छन्दः परब्रह्म परमात्मा देवता प्राणायामि विनियोगः ओम भूः ओम भुवः ओम स्वः ओम महः ओम जनः ओम तपः ओम सत्यम्। ओमापो ज्योतिर्भवतं ब्रह्मभूद्भुवस्वरोम ओम नमो नारायणाय गंगाद्या सर्वतीर्था सन्निहिता सन्तु श्रीगंगे श्रीभागीरथी तच्छञ्जोरावृणीमहे दातुं यज्ञाजा गातुं यज्ञपरिगरीवे स्वस्तिरस्नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्निगातुभयशतं छन्नो अस्तु द्विपदे एषञ्जलुष्पदे ओम शान्ति शान्ति शान्तिः आत्मशरीरशुद्धिरस्तु। कलशार्चनं करिष्ये कलशस्य मुखे विष्णुकण्ठैर्पिधमाहिताः मूले तत्र स्थितो ब्रह्मा मध्ये मातर्गणास्तुताः कुक्षौ तथा गणा सर्वे सप्तद्वीपावसुन्दराः ऋग्वेदोऽथ यजुर्वेदसामवेदो ह्यधर्वणः अंगैश्च सगिरा सर्वे कलहन्तमाहिताः अत्र गायत्री सावित्री शान्तपुष्टिकरी तथा आयान्तु पमदेहस्यादुर्दक्षकारकाः सर्वे समुद्रासरितस्तीर्थानि जलधारदाः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। कलशदेवताभ्यो नमः ध्यान आवाहनादि षोडशोपचार पूजा समर्पयामि। आत्मने नमः अन्तरात्मपरमात्मने नमः गन्धपुष्पाक्षत धूपदीपनैवेद्य नमस्कारार्थोपचार पूजा समर्पयामि। स्वदक्षिणदिग्भागे भूमौ चतुरस्रमण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य रक्षानिधमाधारं शङ्खन्निधाय ओम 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 इति प्रणवेन जलमापूर्य शङ्खाय नमः चक्राय नमः क्षं नरषि भव क्षम् अमृते भव शङ्खं चन्द्रार्कदैवत्यं मध्ये वरुणदेवता पृष्ठे प्रजापतिस्तत्र अग्रे गङ्गा सरस्वती पाञ्चजन्यायत्महे पद्मगर्भाय धीमहि तन्न शङ्खप्रचोदयात् पाञ्चजन्यायत्महे पद्मगर्भाय धीमहि तन्न शङ्खप्रचोदयात् पाञ्चजन्यायत्महे पद्मगर्भाय धीमहि तन्न शङ्खप्रचोदयात् शङ्करतीर्थं कलशोदकं निक्षिप्य देवस्य मूर्ध्यस्त्र प्रोक्ष पूजोपकरणं प्रोक्ष आत्मानं प्रोक्ष शङ्खमध्यस्थितोऽयं भ्रावितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यायुधं दहेत्। भो दीपदेवीरूपस्त्वं कर्मसाक्षीः विघ्नकृत यावत् कर्मसमाप्तिः स्यात् तावत् त्वं सुस्थिरो भव। दीपाधारयन्त्राय नमः महालक्ष्मी नमः षोडशोपचारपूजा समर्पयामि। करिष्यमाणकर्मणः निर्विघ्नेन परिसमाप्त्यर्थं श्रीमहागणपतिप्रसादसिद्ध्यर्थं महागणपतिपूजां करिष्ये। ओम गणानां त्वा गणपतिगुं भवामहे कविं कवीरमुपमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनश्रन्नोदिरसीर्धातरम् ओम भूर्भुवस्वरों श्रीमन्महागणाधीश्वरम् आवाहयामि। आवाहितमहागणाधीश्वराय नमः। ओम ध्यानं समर्पयामि आवाहनं समर्पयामि पात्रं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं समर्पयामि वस्त्रं समर्पयामि उपवीतं समर्पयामि आभरणं समर्पयामि गन्धान् समर्पयामि अक्षतान् समर्पयामि पुष्पाणि च समर्पयामि। पूजां करिष्ये सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः बालचन्द्राय नमः गजाननाय नमः महागणपतये नमः। द्वादश पूजां समर्पयामि।
वनस्पतिरथोत्पन्नो गन्धाढ्यो धूपोत्तमः आग्नेयस्वर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि साध्यं त्रिवर्तयुक्तमन्निधायोजितमया दीपं ग्रहाणदेवेश त्रैलोक्यविरामः दीपं दर्शयामि नैवेद्यार्थे विश्वामित्र ऋषिः गायत्री छन्दस्विधारयता तत्सवितुर्वरेण्यं भर्गो देवस्नेमिः धियो जो न प्रचोदयात् खम् अमृते भव सत्यं त्वत्तेन परिषिञ्चामि महागणपतये नैवेद्यार्थेयं कदलीफलं च महानैवेद्यं निवेदयामि तत्समर्थमस्तु अमृतोपस्रणमसि स्वाहा ओम प्राणाय स्वाहा पानाय स्वाहा ध्यानाय स्वाहा दानाय स्वाहा समानाय स्वाहा ओम ब्रह्मणे स्वाहा मध्ये मृतपानीयं समर्पयामि महागणपतये नमः समर्पिता कदलीफलं च महानैवेद्यं विसर्जयामि तृप्तिरस्तु नीराजने विनियोगः नीराजनार्थे पुष्पाक्षरां समर्पयामि सकलाराधनैस्वर्तितमस्तु ओम क्षेत्रस्याधिपतिं प्रार्थयेत् ओम क्षेत्रस्य प्रतिनामयं हितेने विनामसे यामश्वम्भोषजित्तासनो गणादिऋषे क्षेत्रमानाम् अस्तोष्पतिभ्यां नमः प्रार्थयामि नमस्करोमि हिरण्यगर्भस्समवर्तनाग्रे भूतस्य नाथपुत्रेकासीत् तदाधार पृथ्वीन्द्यामुदेवाङ्कस्मै देवाय अभिषा विधेम सुवर्णपुष्पदक्षिणां समर्पयामि सुमुखश्चैकरन्तश्चाकपिलोकजगन्नकः लम्बोदरश्चविकटो विघ्नादो गणाधिपः धूम्रकेतुर्गणाध्यक्षः पालचन्द्रो द्वादशैतानि नामानि स्फुटयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य निराजते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनौ ध्यायेत् सर्वविघ्नोपशान्तये ॐ स्वस्ति श्रीकृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयप्रार्थे श्वेतवराहकल्पे वैवस्वतः मन्वन्तरे कलियुगे प्रथमपादैर्म्भूदीपे भारतवर्षे भरतखण्डे महामेरो दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहर्षकवर्षे बौद्धावतारे अस्मिन् वर्तमाने नव्यावहारिके प्रभवार्यष्टि संवत्सराणां मध्ये क्रोधिना ब्रह्मत्सरस्य दक्षिणाजने वर्षऋतौ भाद्रपदमासे शुक्लपक्षे अद्य नवम्यां तिथौ वासरस्तु बृहस्पतिवासरयुक्तायां शुभवार शुभयोग शुभकर्ण शुभतिथि शुभनक्षत्रयुक्तायाम् एवं गुणविशेषण विशिष्टायां शुभतिथौ मम उपात्त दुरितक्षय द्वारा श्री परमेश्वर प्रीत्यर्थम अनादि अविद्यावासनया प्रवर्तमाने अस्मिन् महति संसार चक्रे विचित्राभिः कर्म गतिभिः विचित्रासु अनेकासु पशुपक्षि मृगादयो निशो पुनः पुनः अनेकधा जनित्वा केनापि पुण्यकर्म विशेषण इदानीं तन्मनुष्ये द्विजन्म विशेषं प्राप्तवतोः राहुल मैनी नामधेयस्य आर्द्रा नक्षत्रेणस्य सुरेश देवसी नामधेयस्य निष्ठा नक्षत्रेणस्य अमन रविशंकर गंधर्व नामधेयस्य पुनर्नक्षत्रेणस्य रमणीत पुजारी नामधेयस्य अनुराधा नक्षत्रेणस्य सुनील चोलके नामधेयस्य विशाखा नक्षत्रेणस्य हरीश कुमार नामधेयस्य पुनर्नक्षत्रेणस्य गंधर्व दिलीप नामधेयस्य निष्ठा नक्षत्रेणस्य गजानंद तिरदार नामधेयस्य स्वाति नक्षत्रेणस्य संचित नामधेयस्य आश्लेषा नक्षत्रेणस्य कौशिक कुमार नामधेयस्य मूला नक्षत्रेणस्य रमेश पिंपल नामधेयस्य आश्लेषा नक्षत्रेणस्य कल्ल हर्षवर्धन नामधेयस्य पुष्या नक्षत्रेणस्य चेकुरी वेंकटराजशेखर नामधेयस्य उत्तराभाद्रा नक्षत्रेणस्य पूर्व बाबा साहेब पूजारी नामधेयस्य पूराभगुनी नक्षत्रेणस्य प्रिया बेळलगी नामधेयस्य ज्येष्ठा नक्षत्रेणस्य नागवेन्द्र नामधेयस्य विशाखा नक्षत्रेणस्य राजू नामधेयस्य निष्ठा नक्षत्रेणस्य सुधीर नृसिंहमूर्ति नामधेयस्य शतविशा नक्षत्रेणस्य नीतुश्री नाम्याः अनुराधा नक्षत्रेणाताजाः हेमेन्द्रराव नामधेयस्य उत्तराषाढा नक्षत्रेणस्य जयराणी विजय देशमानि नामधेयस्य मूला नक्षत्रेणस्य हंचिनाळ नामधेयस्य आशिक हंचिनाळ नामधेयस्य आर्द्रा नक्षत्रेणस्य धनुष नामधेयस्य शेषा नक्षत्रेणस्य मोरप्पगौड नामधेयस्य मघा नक्षत्रेणस्य रक्षित नामधेयस्य चित्ता नक्षत्रेणस्य निहारिका नाम्न्या अनुराधा नक्षत्रेणाताजाः रविचन्द्र नामधेयस्य स्वाति नक्षत्रेणातस्य श्रीधर सुरेश शेठ नामधेयस्य उत्तराषाढा नक्षत्रेणस्य लोकेश गौड शशिकुमार नामधेयस्य भरणी नक्षत्रेणस्य अभिज्ञा नाम्न्याः कृतिका नक्षत्रेणाताजाः भरत नामधेयस्य पूर्वाषाढा नक्षत्रेणस्य मंजुनाथ नामधेयस्य श्रीधर नक्षत्रेणातस्य अन्नपूर्णा नाम्न्याः श्री नक्षत्रेणाताजाः अनिल माली नामधेयस्य मघा नक्षत्रेणस्य अनुभतीजा नाम्न्याः कृतिका नक्षत्रेणस्य अशोक यादव नामधेयस्य उत्तराभाद्रा नक्षत्रेणस्य अनिल कुमार नामधेयस्य कृतिका नक्षत्रेणस्य मंगला नाम्न्याः मघा नक्षत्रेणाताजाः
हर्षिता नाम्न्याः पुष्यानकृते जातायाः वृणी नाम्न्याः पुष्यानकृते जातायाः अद्विक् नामधेयस्याः रोहिणी कृते जातस्याः जयश्रवी पाण्डे नामधेयाः ज्येष्ठानकृते जातस्याः मल्लिकार्जुन मरिगप्प चौगल नामधेयस्याः पुनर्दोनकृते जातस्याः योगेश नामधेयस्याः बोलानकृते जातस्याः धीरज कुमार नामधेयस्याः उत्तराभाद्रानकृते जातस्याः शंकर नामधेयस्याः कृतिका नक्षत्रे जातस्याः नेत्रावती नाम्न्याः मखानकृते जातस्याः नवीन कुमार नामधेयस्याः श्रवणानकृते जातस्याः अश्विनी नाम्न्याः पुष्यानकृते जातस्याः शिवकुमार नामधेयस्याः उत्तराभाद्रानकृते जातस्याः लक्ष्मी नाम्न्याः अश्विनी नक्षत्रे जातस्याः लिंगराज संपगा विनामधेयस्याः पुनर्दोनकृते जातस्याः किरण कुमार नामधेयस्याः वृषणानकृते जातस्याः श्रीधर नेल्लित्ताय नामधेयस्याः अनुराधानकृते जातस्याः श्रीमती विद्यालक्ष्मी नाम्न्याः मखानकृते जातायाः रतीश नामधेयस्याः अश्विनीनकृते जातस्याः सतीश नामधेयस्याः भरणीनकृते जातस्याः वीरेन्द्र नामधेयस्याः रोहिणीनकृते जातस्याः अभिषेक अश्वला नामधेयस्याः श्रवणानकृते जातस्याः मोनिषा नाम्न्याः भूराप्रतुनीनकृते जातस्याः गणेश ओंकार कृते नामधेयस्याः आर्द्रानकृते जातस्याः श्रीरांक नामधेयस्याः मृगशिरानकृते जातस्याः नागेश नामधेयस्याः पुष्यानकृते जातस्याः नागेश नामधेयस्याः पुष्यानकृते जातस्याः दुर्गा प्रसाद नामधेयस्याः उत्तराभाद्रानकृते जातस्याः स्वाति नाम्न्याः स्वातिनकृते जातायाः पवन कुमार नामधेयस्याः रोहिणीनकृते जातस्याः रवीन्द्रनाथ बंगाळे नामधेयस्याः शतभिषानकृते जातस्याः रक्षित नामधेयस्याः स्वातिनकृते जातस्याः बेबी नाम्न्याः स्वातिनकृते जातायाः शिवशरण नामधेयस्याः पुष्यानकृते जातस्याः जयेश तुकाराम पाटिल नामधेयस्याः श्रवणानकृते जातस्याः रंगराज नामधेयस्याः चित्तानकृते जातस्याः अन्वित भट्ट नामधेयस्याः रोहिणीनकृते जातस्याः प्रशांत नामधेयस्याः पुष्यानकृते जातस्याः शुभकर नामधेयस्याः उत्तराभाद्रानकृते जातस्याः रघुल नामधेयस्याः चित्तानकृते जातस्याः काणिक राज नामधेयस्याः पुनर्दोनकृते जातस्याः रुचिता नाम्न्याः स्वातिनक्षत्रे जातायाः लोकेश नामधेयस्याः श्रीनकृते जातस्याः चंद्रशेखर नामधेयस्याः रेवती नक्षत्रे जातस्याः रामजी नामधेयस्याः रोहिणीनकृते जातस्याः त्रिशाला नाम्न्याः विशाखानकृते जातायाः राहुल सिद्धराम कंबार नामधेयस्याः श्रीनकृते जातस्याः शिवशंकर गौड़ नामधेयस्याः श्रवणानकृते जातस्याः मोहित वर्मा नामधेयस्याः अश्विनीनकृते जातस्याः उदय कुमार गौड़ नामधेयस्याः कृतिकानकृते जातस्याः सौरभ कौशिक नामधेयस्याः शतभिषानकृते जातस्याः चंदन नामधेयस्याः श्रीनकृते जातस्याः नवीन कुमार स्वामी नामधेयस्याः पुष्यानकृते जातस्याः राघवेन्द्र सक्सेना नामधेयस्याः पुनर्दोनकृते जातस्याः देवेन्द्र कुमार प्रजापति नामधेयस्याः पूर्वाभाद्रानकृते जातस्याः शतावर रजनीकांत नामधेयस्याः चित्तानकृते जातस्याः वीरवेंकट नाग सोम पवन कुमार नामधेयस्याः रोहिणीनकृते जातस्याः सान्वी नाम्न्याः शतभिषानकृते जातायाः मणिचौपाल नामधेयस्याः श्रवणानकृते जातस्याः मंजुनाथ मोहिते नामधेयस्याः मूलानकृते जातस्याः प्रभाकर नामधेयस्याः चित्तानकृते जातस्याः अमिता नाम्न्याः अमिता हल्दर जश नामधेयस्याः मृगशिरानकृते जातस्याः रोहित शरम नामधेयस्याः आदित्य पांडे नामधेयस्याः उत्तराभाद्रानकृते जातस्याः दोबो प्रिया दश नामधेयस्याः उत्तराभाद्रानकृते जातस्याः अमरधाम जाधव नामधेयस्याः मघानकृते जातस्याः सौंदर्या वसिष्ठ नामधेयस्याः पूर्वाभकुलीनकृते जातस्याः अनिर्बन जश नामधेयस्याः धनिष्ठानकृते जातस्याः अरुण कुमार नामधेयस्याः शतभिषानकृते जातस्याः शिवेन्द्र पांडे नामधेयस्याः अश्विनीनकृते जातस्याः प्रशांत नामधेयस्याः अश्लेषानकृते जातस्याः जाह्नवी होले च नामधेयस्याः जाह्नवी होले च नामधेयस्याः श्रवणानकृते जातस्याः हितैषी सागर नामधेयस्याः पुष्यानकृते जातस्याः संजय नामधेयस्याः पूर्वाभाद्रानकृते जातस्याः उदय ध्रुवेश नामधेयस्याः अश्विनीनकृते जातस्याः ईश्वर प्रसाद नामधेयस्याः पूर्वाफलकुलीनकृते जातस्याः पूर्णिमा नाम्न्याः वृणीनकृते जातायाः मिशिता नाम्न्याः मघानकृते जातायाः सुनील कुमार नामधेयस्याः पूर्वाषाढानकृते जातस्याः नागवेणी नाम्न्याः विशाखानकृते जातायाः गुरुप्रसाद नामधेयस्याः स्वातिनकृते जातस्याः अश्विन नामधेयस्याः श्रीनकृते जातस्याः अजिंक्य गजानन जमादार नामधेयस्याः श्रवणानकृते जातस्याः दीपक चिक्कनासु नामधेयस्याः उत्तराभाद्रानकृते जातस्याः कल्लेश अरुण कुमार व्यास नामधेयस्याः मृगशिरानकृते जातस्याः शुभम मंडल नामधेयस्याः उत्तराषाढानकृते जातस्याः मंजुनाथ गंजी नामधेयस्याः श्रवणानकृते जातस्याः अक्षय नामधेयस्याः पुनर्दोनकृते जातस्याः संतोष कुमार नामधेयस्याः पुनर्दोनकृते जातस्याः अक्षय नामधेयस्याः मृगशिरानकृते जातस्याः अंजलि सक्सेना नाम्न्याः
धनिष्ठानक्तेजातायाः प्रज्योत् पुन्वट्कर् नामधेयस्य उत्तराफल्गुनीनक्तेजास्य किशोर मारुति पवार नामधेयस्य पुनसोनक्तेजास्य अनुजा अविनाश गोखले नामधेयस्य पुरानक्तेजास्य मुकुंद दिलीप वैष्णव नामधेयस्य पुराफल्गुनीनक्तेजास्य जिमशीभाई धनजीभाई गाजीपारा नामधेयस्य ज्येष्ठानक्तेजास्य रितेश अशोक खारत नामधेयस्य चित्तानक्तेजास्य बाबा साहेब माधवई नामधेयस्य मृगशिरानक्तेजास्य दत्तात्रेय यादव बागुल नामधेयस्य मूलानक्तेजास्य प्रशांत शंकर रसायल नामधेयस्य उष्यानक्तेजास्य किरण पोपट अहिरे नामधेयस्य उष्यानक्तेजास्य अमन यादव नामधेयस्य चित्तानक्तेजास्य सनत तिवारी नामधेयस्य पूर्वाभाद्रानक्तेजास्य विपिन कुमार पांडे नामधेयस्य रणीनक्तेजास्य सूरज कुमार जगन्नाथ कुटे नामधेयस्य पुनसोनक्तेजास्य विपिन कुमार पांडे नामधेयस्य रणीनक्तेजास्य रामसिंह रजपूत नामधेयस्य तेजानक्तेजास्य समाधान धर्मसांगले नामधेयस्य ज्येष्ठानक्तेजास्य प्रशांत जमाडे नामधेयस्य प्रशांत जमदाडे नामधेयस्य श्रवणानक्तेजास्य वंशम नामधेयस्य रोहिणीनक्तेजास्य श्याम देवेंद्र पांडे नामधेयस्य ऋषरानक्तेजास्य शिवाजी सिंधु गायकवाड़ नामधेयस्य पुराषाणानक्तेजास्य देविदास राधा किशन जरहात नामधेयस्य श्रवणानक्तेजास्य गणेश रेवण सिद्धप्प करंज नामधेयस्य श्रवणानक्तेजास्य केतन अनिलभाई पंचसारा नामधेयस्य आर्द्रानक्तेजास्य नरेश मधुसूदन लोटलीकर नामधेयस्य उत्तराभाद्रानक्तेजास्य विठल सीताराम भंडारकर नामधेयस्य हस्तानक्तेजास्य शांता हासन लालवाणी नामधेयस्य आर्द्रानक्तेजास्य धर्मेंद्र कुमार नामधेयस्य आर्द्रानक्तेजास्य प्रवीण लक्षकर नामधेयस्य चित्तानक्तेजास्य संदीप राजाराम शिंगड़े नामधेयस्य पुष्यानक्तेजास्य कुशाल दिलीप भांद्रे नामधेयस्य उत्तराषाढ़ानक्तेजास्य सृष्टि वाजपेयी नामधेयस्य कृतिकानक्तेजास्य करिश्मा जाधव नामधेयस्य शतशानक्तेजास्य सोहम नामधेयस्य पूर्वाभाद्रानक्तेजास्य माधवी सोमवंशी नामधेयस्य नाम्याः हस्तानक्तेजातायाः सुनील गणेश पडगांकर नामधेयस्य अनुराधानक्तेजास्य राजश्री गांकेट खर्ग नामधेयस्य पुष्यानक्तेजास्य स्वप्निल संतोष कुरिल नामधेयस्य पुनसोनक्तेजास्य मानवी घुसेन नामधेयस्य पूर्वाफल्गुनीनक्तेजास्य मोहक महेश्वरी नामधेयस्य पूर्वाफल्गुनीनक्तेजास्य वरुण महेश्वरी नामधेयस्य मृगशिरानक्तेजास्य राधेश्याम मधुकर डांगे नामधेयस्य कृतिकानक्तेजास्य आशुतोष सिंघाल नामधेयस्य भरणीनक्तेजास्य आशुतोष सिंघाल नामधेयस्य भरणीनक्तेजास्य राजू काशीनाथ सिंधे नामधेयस्य मघानक्तेजास्य सुजय राजेंद्र कासर नामधेयस्य भरणीनक्तेजास्य गगनदीप कलुचा नामधेयस्य धनिष्ठानक्तेजास्य दिनेश कुमार मिश्रा नामधेयस्य श्रवणानक्तेजास्य मनोज मिश्रा नामधेयस्य मघानक्तेजास्य अमित विजयवर्गीय नामधेयस्य श्रवणानक्तेजास्य शास्त्री अर्जेश ललित भट्ट नामधेयस्य चित्तानक्तेजास्य कमलेश बोस नामधेयस्य पुनसोनक्तेजास्य संतोष कुमार सोनी नामधेयस्य पूर्वाभाद्रानक्तेजास्य लक्ष्मण सिंह जाडोद नामधेयस्य भरणीनक्तेजास्य धर्मेंद्र कुमार नामधेयस्य रोहिणीनक्तेजास्य पिंकू साहू नामधेयस्य मृगशिरानक्तेजास्य सुमंत कुमार सिंह नामधेयस्य रोहिणीनक्तेजास्य प्रभात कुमार वर्मा नामधेयस्य उत्तराफल्गुनीनक्तेजास्य शुभम सिंह नामधेयस्य मूलानक्तेजास्य जितेंद्र कुमार त्रिपाठी नामधेयस्य पुष्यानक्तेजास्य सुनील मुल्तानी नामधेयस्य शतभिषानक्तेजास्य राकेश कुमार नामधेयस्य श्रवणानक्तेजास्य अजय सिंह ठाकुर नामधेयस्य उत्तराषाढ़ानक्तेजास्य अनिल राय दास गुप्त नामधेयस्य भरणीनक्तेजास्य सुमंत कुमार सिंह नामधेयस्य रोहिणीनक्तेजास्य आकाश श्रीराम डोंगरे नामधेयस्य सुनीनक्तेजास्य महेश दिनकर भर्गाजे नामधेयस्य मघानक्तेजास्य प्रतिमा भगत नामधेयस्य सुनीनक्तेजास्य परमपाल सिंह नामधेयस्य अश्विनक्तेजास्य राजेश कुमारी भारद्वाज नामधेयस्य रोहिणीनक्तेजास्य राजेश कुमारी भारद्वाज नामधेयस्य रोहिणीनक्तेजास्य नरेंद्र कुशवाहा नामधेयस्य अश्विनक्तेजास्य महावीर प्रसाद द्विवज नामधेयस्य अश्विनक्तेजास्य अनूप चौधरी नामधेयस्य रोहिणीनक्तेजास्य चंदन कुमार कुमारी नामधेयस्य पूर्वाभाद्रानक्तेजास्य मदन नामधेयस्य उत्तराभाद्रानक्तेजास्य बाबूशंकर
उडमे नवार्नामधेयस्य क्रीडस्य सुरेश कुमार चौधरी नामधेयस्य बुराभाग क्रीडस्य मुकेश कुमार भारद्वाज नामधेयस्य हस्तान क्रीडस्य जोयिडि चौधरी नामधेयस्य मकान क्रीडस्य मुकेश दवे नामधेयस्य धनेन क्रीडस्य दानेश्वर नामधेयस्य उदाहरण क्रीडस्य हरेश कुमार नामधेयस्य क्रीडस्य अखिलेश कुमार नामधेयस्य क्रीडस्य प्रवीण कुमार नामधेयस्य अनुराधा क्रीडस्य हेमंत यशवंत गुहारे नामधेयस्य विशाल क्रीडस्य शिवानी सिंह नामधेयस्य क्रीडस्य सुभाष कुमार नामधेयस्य विशाल क्रीडस्य घनश्याम नायक नामधेयस्य प्रतिकार क्रीडस्य महोत्साह नामधेयस्य सुनील क्रीडस्य कृष्णदेव शर्मा नामधेयस्य पूर्वाभा क्रीडस्य शक्ति सिंह नामधेयस्य उत्तराखंड क्रीडस्य राकेश कुमार नामधेयस्य धरणीर क्रीडस्य प्रदीप कुमार नामधेयस्य क्रीडस्य खुशी नामधेयस्य सुनील क्रीडस्य भावना बिन नारायण भाई रबारी नामधेयस्य मूलान क्रीडस्य विनय कुमार पांडे नामधेयस्य अनुराधान क्रीडस्य चोगलाल गर्ग नामधेयस्य मृगशरान क्रीडस्य कुलदीप भाटी नामधेयस्य धनिष्ठान क्रीडस्य गर्ग जगदीश नामधेयस्य उत्तराफल कुनेन क्रीडस्य मुरलीधर यादव नामधेयस्य ज्येष्ठान क्रीडस्य धनंजय शुक्ला नामधेयस्य श्रवणान क्रीडस्य गोपाल लाल शर्मा नामधेयस्य शत्रुजान क्रीडस्य गजेंद्र शर्मा नामधेयस्य पुनर्वसुन क्रीडस्य अमित गुप्ता नामधेयस्य अश्विन क्रीडस्य नबनिता दास नामधेयस्य पुष्यान क्रीडस्य निर्मलेन्दु जोरदार नामधेयस्य अनुराधान क्रीडस्य राधेश्याम विश्वकर्मा नामधेयस्य मृगजरान क्रीडस्य बीके तुबे नामधेयस्य ज्येष्ठान क्रीडस्य हेमंत कुमार नामधेयस्य हेमलिंग नामधेयस्य हेमंत कुमार नामधेयस्य मूलान क्रीडस्य शुभम चौधरी नामधेयस्य स्वेन क्रीडस्य सुबोध प्रधान नामधेयस्य रोहिणी क्रीडस्य अमन तिवारी नामधेयस्य डेरान क्रीडस्य अमर वड्वानी नामधेयस्य स्वेन क्रीडस्य जानिरालिंग नामधेयस्य उत्तराषाढन क्रीडस्य जानिरालिंग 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 उत्तराषाढन क्रीडस्य विश्वंभर मुंडे नामधेयस्य चित्तान क्रीडस्य अमित कुमार नामधेयस्य स्वेन क्रीडस्य आनंद गणपति गुजार नामधेयस्य पुष्यान क्रीडस्य कौशल मिश्रा नामधेयस्य स्वेन क्रीडस्य कौशल मिश्रा अश्विन क्रीडस्य सचिन पांडे नामधेयस्य पुष्यान क्रीडस्य दिलीप कुमार अवस्थी नामधेयस्य अनुराधा क्रीडस्य आकाश सिंह राजवत नामधेयस्य अश्लेषान क्रीडस्य सचिन चौहान नामधेयस्य रोहिणी क्रीडस्य शिवेंद्र पांडे नामधेयस्य रोहिणी क्रीडस्य राघवेंद्र प्रताप सिंह नामधेयस्य रेवतीन क्रीडस्य गुरुदत्त नामधेयस्य धनिष्ठान क्रीडस्य सुकन्या नाम्याः मघान क्रीडातायाः कल्लेश नामधेयस्य मघान क्रीडस्य बसवराज नामधेयस्य कृतिकान क्रीडस्य आनंद कुमार नामधेयस्य प्रणीन क्रीडस्य विजय कुमार नामधेयस्य रोहिणी क्रीडस्य अनिता प्रसाद नामधेयस्य कृतिकान क्रीडस्य कुमार नामधेयस्य रुद्रान क्रीडस्य मणिकुमार नामधेयस्य उत्तराभातान क्रीडस्य नाटम्ब नामधेयस्य शतभिषान क्रीडातस्य रामकृष्ण नामधेयस्य उत्तराभुनीन क्रीडस्य रमेश नामधेयस्य पुराभातान क्रीडस्य सहनान अम्याः वृणीन क्रीडातायाः मुरली नामधेयस्य अश्विनीन क्रीडस्य शिल्पा नाम्याः श्रवणान क्रीडातायाः हरीश कुमार नामधेयस्य प्रोसोर क्रीडस्य वेंकटेश खार्वी नामधेयस्य गोविंद खार्वी नामधेयस्य मृगशिरान क्रीडातस्य जयंत दुर्गप्प मुगेर नामधेयस्य उत्तराषाढान क्रीडस्य धनलक्ष्मी नाम्याः उत्तराषाढान मूलान क्रीडातायाः मीनाक्षी नाम्याः मूलान क्रीडातायाः नारायण स्वामी नामधेयस्य पुष्यान क्रीडस्य पुरस्तम्भ नामधेयस्य नाम्याः स्थान क्रीडातायाः ईरण्य कंबरगणवी नामधेयस्य अनुराधान क्रीडस्य अय्यप्प नामधेयस्य उत्तराफल कुनीन क्रीडस्य राजम्बा नाम्याः उत्तरशतभिषान क्रीडातायाः आनंद दुंडय्य शिरकोल मठ नामधेयस्य पुष्यान क्रीडस्य श्रुति नाम्याः विशाखान क्रीडातायाः दिलीप कुमार नामधेयस्य पुष्यान क्रीडातस्य पल्लवी नाम्याः पुनर्सोन क्रीडातायाः वेंकटेश नामधेयस्य बृहरान क्रीडातस्य महांतेश नामधेयस्य अधीन क्रीडास्य सुंदरा नाम्याः उत्तराभाद्रान क्रीडातस्य जातायाः संपत् नामधेयस्य उत्तराभाद् पूर्वाभाद्रान क्रीडातस्य
प्रदीप नामधेयस्य पूर्वाभाद्रा नक्षत्रेजातस्य चन्नवीर अशोक नावलगी नामधेयस्य चित्तानक्षत्रेजातस्य मलियप्प काटन नामधेयस्य मूला नक्षत्रेजातस्य वरुण जगताप नामधेयस्य रोहिणी नक्षत्रेजातस्य चंद्रशेखर नामधेयस्य रेवती नक्षत्रेजातस्य कृष्णनामधेयस्य हस्ता नक्षत्रेजातस्य राघवेन्द्र कुलकर्णी नामधेयस्य अर्द्रा नक्षत्रेजातस्य चन्देगौड नामधेयस्य सोडा नक्षत्रेजातस्य लक्ष्मण अण्णप्प अंबी नामधेयस्य अश्विनी नक्षत्रेजातस्य गोपाल नामधेयस्य पूर्वाभाद्रा नक्षत्रेजातस्य उत्तराभाद्रा नक्षत्रेजातस्य वेंकटेश वैकुण्ठमय्य नामधेयस्य पुनर्वसो नक्षत्रेजातस्य आनन्द नामधेयस्य कृत्तिका नक्षत्रेजातस्य देवकी नाम्याः रेवती नक्षत्रेजातायाः प्रीति नाम्याः उत्तराभाद्रा नक्षत्रेजातायाः चन्द्रोत् नामधेयस्य रेवती नक्षत्रेजातस्य जयराज नामधेयस्य अश्विनी नक्षत्रेजातस्य निहारिका जगदीश नामधेयस्य अनुराधा नक्षत्रेजातस्य राघवेन्द्र नामधेयस्य पूर्वाभाद्रा नक्षत्रेजातस्य दर्शन कुमार नामधेयस्य उत्तराषाढा नक्षत्रेजातस्य विद्यालिंगप्प नामधेयस्य भरणी नक्षत्रेजातस्य बसवनगौड रुद्रगौड रायनगौड नामधेयस्य मूला नक्षत्रेजातस्य विधानाम्याः उत्तराभाद्रा नक्षत्रेजातायाः नन्दा श्रीधर नामधेयस्य कृत्तिका नक्षत्रेजातस्य गायत्री नाम्याः रोहिणी नक्षत्रेजातायाः भुजंग नामधेयस्य धनिष्ठा नक्षत्रेजातस्य परमेश्वरी नामधेयस्य पूर्वाषाढा नक्षत्रेजातस्य भारद्वाज नामधेयस्य उत्तराषाढा नक्षत्रेजातस्य प्रकाश वरद नामधेयस्य रेवती नक्षत्रेजातस्य मंजुनाथ नामधेयस्य मघा नक्षत्रेजातस्य वेंकटेश मंजुगौड नामधेयस्य शतविशा नक्षत्रेजातस्य उमादेवी नाम्याः रेवती नक्षत्रेजातायाः नारायण स्वामी नामधेयस्य अश्विनी नक्षत्रेजातस्य चिरंजीवी कुलकर्णी नामधेयस्य मृगशिरा नक्षत्रेजातस्य रमेश हेडनवर नामधेयस्य रोहिणी नक्षत्रेजातस्य भाग्यलक्ष्मी नाम्याः स्वाति नक्षत्रेजातायाः बोरण्ड नामधेयस्य उत्तराफल्गुनी नक्षत्रेजातस्य शंभुलिंग कल्लिगुड्ड नामधेयस्य पूर्वाभाद्रा नक्षत्रेजातस्य प्रकाश श्रीनिवास पटगार नामधेयस्य चित्ता नक्षत्रेजातस्य नागराज नामधेयस्य पुरोषो नक्षत्रेजातस्य राजेश नामधेयस्य स्वाति नक्षत्रेजातस्य अभिषेक नामधेयस्य रोहिणी नक्षत्रेजातस्य वेंकनगौड चिंतामणि नामधेयस्य हस्ता नक्षत्रेजातस्य आकाश गौड नामधेयस्य उत्तराफल्गुनी नक्षत्रेजातस्य सुमति अरुण गोलसंगी नामधेयस्य वृषरा नक्षत्रेजातस्य मदन कुमार नामधेयस्य उत्तराषाढा नक्षत्रेजातस्य जयलक्ष्मी वेंकटरमण हेगड़े नामधेयस्य श्रवणा नक्षत्रेजातस्य प्रवीण प्रकाश वयस् नामधेयस्य धनिष्ठा नक्षत्रेजातस्य मंजुनाथ गौड नामधेयस्य जन मंजुनाथ गौड नामधेयस्य अवघा नक्षत्रेजातस्य वैष्णवी नाम्याः मृगशिरा नक्षत्रेजातायाः श्रीकांत रेड्डी नामधेयस्य कृत्तिका नक्षत्रेजातस्य सदानंद पूजारी नामधेयस्य भरणी नक्षत्रेजातस्य वेंकटेश गणपति मांड्रे नामधेयस्य रोहिणी नक्षत्रेजातस्य सुप्रिया नाम्याः शतविशा नक्षत्रेजातस्य पुष्पराज नामधेयस्य हस्ता नक्षत्रेजातस्य तेजस्विनी नाम्याः धनिष्ठा नक्षत्रेजातायाः मंजुनाथ नामधेयस्य पूर्वाभाद्रा नक्षत्रेजातस्य तेजस्विनी नाम्याः विशाखा नक्षत्रेजातायाः वीरेश घोरकनवर नामधेयस्य उत्तराषाढा नक्षत्रेजातस्य हर्षिणी नाम्याः पुरसो नक्षत्रेजातायाः चन्दन नामधेयस्य रेवती नक्षत्रेजातस्य कोट्रेश परप्पहमलद नामधेयस्य पुनर्वसो नक्षत्रेजातस्य मधुकुमार नामधेयस्य चेतन कुमार नामधेयस्य श्री नक्षत्रेजातस्य चेतन नामधेयस्य श्री नक्षत्रेजातस्य राघवेन्द्र माधवनायक नामधेयस्य श्रवणा नक्षत्रेजातस्य प्रसाद नामधेयस्य शतविशा नक्षत्रेजातस्य जयलक्ष्मी नाम्याः उत्तराभाद्रा नक्षत्रेजातायाः संगम नामधेयस्य शतविशा नक्षत्रेजातस्य रेणुका नाम्याः अर्द्रा नक्षत्रेजातायाः मंजुनाथ नामधेयस्य अर्द्रा नक्षत्रेजातस्य शिवकुमार नामधेयस्य श्री नक्षत्रेजातस्य नागराज नामधेयस्य स्वाति नक्षत्रेजातस्य चेतन कुमार नामधेयस्य श्री नक्षत्रेजातस्य नागराज महादेव प्रबल्लारी नामधेयस्य अनुराधा नक्षत्रेजातस्य बेट्टस्वामी नामधेयस्य पूर्वाभाद्रा नक्षत्रेजातस्य नंदीश नामधेयस्य अनुराधा नक्षत्रेजातस्य कुमार नामधेयस्य श्रवणा नक्षत्रेजातस्य नागराज भट्ट नामधेयस्य रोहिणी नक्षत्रेजातस्य जगदीश नामधेयस्य उत्तराषाढा नक्षत्रेजातस्य मोहन शास्त्रीगळ नामधेयस्य वड्नाळ नामधेयस्य पूर्वाफल्गुनी नक्षत्रेजातस्य रेवय्य नामधेयस्य स्वाति नक्षत्रेजातस्य जयप्रकाश नामधेयस्य उत्तराषाढा नक्षत्रेजातस्य मंजुनाथ नामधेयस्य वृषरा नक्षत्रेजातस्य जयदेवप्प शोभानी नामधेयस्य उत्तराभाद्रा नक्षत्रेजातस्य संतोष कुमार नामधेयस्य पूर्वा नक्षत्रेजातस्य जानिक पूजारी नामधेयस्य शतविशा नक्षत्रेजातस्य शरणम्म करिबसप्प नामधेयस्य स्वाति नक्षत्रेजातस्य महेश कुमार नामधेयस्य कृत्तिका नक्षत्रेजातस्य श्रीधर नामधेयस्य श्रवणा नक्षत्रेजातस्य गणपति नामधेयस्य हस्ता नक्षत्रेजातस्य गायत्री नाम्याः धनिष्ठा नक्षत्रेजातायाः वीरभद्रज केरुडी मठ नामधेयस्य उत्तराफल्गुनी नक्षत्रेजातस्य संतोष कुमार नामधेयस्य शतभिषा नक्षत्रेजातस्य ऋतु नामधेयस्य विशाखा नक्षत्रेजातस्य धनुष्कांत नामधेयस्य उत्तराषाढा नक्षत्रेजातस्य मृत्युंजय स्वामी नामधेयस्य हस्ता नक्षत्रेजातस्य सिद्धलिंग स्वामी नामधेयस्य रविशरा नक्षत्रेजातस्य ईश्वर करेप्पन यलगी नामधेयस्य पुष्या नक्षत्रेजातस्य जय श्रीनाम्याः उत्तराषाढा नक्षत्रेजातायाः गुरुमूर्तय्य वीरय्य यरगंबलिमठ नामधेयस्य स्वाति नक्षत्रेजातस्य कीर्तनाम्याः
आर्द्रानक्तेजस्य मल्लिकार्जुन तोटनामधेयस्य श्रीनक्तेजस्य मोक्षनामधेयस्य पूर्वाभाद्रानक्तेजस्य हरिनाथनामधेयस्य वृषोक्तेजस्य सुरेश कश्यप नामधेयस्य शतविशानक्तेजस्य गगन लोकेश्वरनामधेयस्य दृष्टानक्तेजस्य अभिषेक डंगापुरनामधेयस्य वृणक्तेजस्य भोर्णनामधेयस्य पूर्वाभाद्रानक्तेजस्य रमेशप्प मंडलगेरिनामधेयस्य श्रीनक्तेजस्य पुष्पाञ्जलिनाम्न्याः उत्तराषाढानक्तेजतायाः नागराजनामधेयस्य विराधानक्तेजस्य चंद्रशेखरबाबुनामधेयस्य उत्तराफलकुनीनक्तेजस्य प्रेम नामधेय प्रेम करंगाव नामधेयस्य श्रीनक्तेजस्य कुमुदानाम्न्याः अर्धनानक्तेजतायाः शशिकुमार नामधेयस्य पुष्यानक्तेजस्य कार्तिक नामधेयस्य अर्धनानक्तेजस्य दिव्या आचार नामधेयस्य पूर्वाभाद्रानक्तेजस्य गोकुल राज नामधेयस्य शतविशानक्तेजस्य संतोष नामधेयस्य पुष्यानक्तेजस्य हरीश गणेश गौड़ नामधेयस्य पुनसोनक्तेजस्य श्रीकांत नामधेयस्य धृष्टानक्तेजस्य रुद्रेश नामधेयस्य पुनसोनक्तेजस्य बसवराज नामधेयस्य पूर्वाभरकुनीनक्तेजस्य रोशन नामधेयस्य अधीनक्तेजस्य चंद्रशेखर आचार्य नामधेयस्य रेवतीनक्तेजस्य अरुणानाम्याः उत्तराषाढानक्तेजतायाः वामदेव नामधेयस्य रोहिणीनक्तेजस्य सूर्यप्रकाश नामधेयस्य अधीनक्तेजस्य धनञ्जय नामधेयस्य पूर्वाफलकुनीनक्तेजस्य संतोष कुमार नामधेयस्य शतविशानक्तेजस्य नागेन्द्र आचार्य नामधेयस्य रोहिणीनक्तेजस्य मल्लिकार्जुन कवाडगी नामधेयस्य रोहिणीनक्तेजस्य मंजुनाथ अशोक बडिगेर नामधेयस्य मघानक्तेजस्य योगेश नामधेयस्य पूर्वाषाढानक्तेजस्य चंदन नामधेयस्य रेवतीनक्तेजस्य कुमार नामधेयस्य विहरानक्तेजस्य सुनील कुमार नामधेयस्य शतविशानक्तेजस्य मल्लेश नामधेयस्य पूर्वाभरकुनीनक्तेजस्य ध्रुवी पूजारी नामधेयस्य पूर्वाषाढानक्तेजस्य केशवरञ्जन नामधेयस्य पुनरुसोनक्तेजस्य सागर रामप्प हरिजन नामधेयस्य कृतिकानक्तेजस्य शंकरगौड़ नामधेयस्य चित्तानक्तेजस्य रोहिताश्व नामधेयस्य वणीनक्तेजस्य दिव्यश्री अच्युत नामधेयस्य पूर्वाभाद्रानक्तेजस्य लिंगराज गरग नामधेयस्य भरणीनक्तेजस्य मंजु नामधेयस्य स्थानक्तेजस्य वेणुकुमार नामधेयस्य रोहिणीनक्तेजस्य शिवराज नामधेयस्य उत्तराषाढानक्तेजस्य मृणानाम्याः वणिहरानक्तेजतायाः संदीप कुमार नामधेयस्य अनुराधानक्तेजस्य प्रज्वल नामधेयस्य स्थानक्तेजस्य गुरुपादय्य मल्लय्य मठद नामधेयस्य भरणीनक्तेजस्य भरतकुमार नामधेयस्य सचिन नामधेयस्य पूर्वाषाढानक्तेजस्य मंजुनाथ गोडी नामधेयस्य स्वाधीनक्तेजस्य बसवराज चिन्नस्वामप्प अल्लाडिकट्टि नामधेयस्य कृतिकानक्तेजस्य चेतन कुमार नामधेयस्य श्रीनक्तेजस्य चंद्रकांत नामधेयस्य रेवतीनक्तेजस्य रूपा मूडर नामधेयस्य स्वातिनक्तेजस्य कुमार नामधेयस्य विहरानक्तेजस्य दुरेस्वामी नामधेयस्य रेवतीनक्तेजस्य परमशिवय्य नामधेयस्य रोहिणीनक्तेजस्य गणेश मांकाळिगौड नामधेयस्य आर्द्रानक्तेजस्य वसंत रोजिवेट नामधेयस्य शतविशानक्तेजस्य अभिषेक नामधेयस्य रोहिणीनक्तेजस्य अक्कमहादेवी नाम्न्याः उत्तराषाढानक्तेजस्य अद्विक नामधेयस्य मघानक्तेजस्य बसवराज नामधेयस्य टीडानक्तेजस्य सर्वेषां सहकुटुम्बानां क्षेमस्थैर्यवीर्यभयारोग्य ऐश्वर्यावृद्ध्यर्थं धर्मार्थकाममोक्षाख्यसतो विधफलगुरुणार्थसिद्ध्यर्थं समस्तविधसौभाग्यप्राप्त्यर्थं सर्वेषाम् आस्तिकभक्तमहाजनानां सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासात् जन्मप्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धकेषु च जाग्रत्स्वप्नसुप्त्यवस्थासु मनोवाक्काय कर्मेन्द्रिय ज्ञानेन्द्रिय व्यापारैः कामक्रोधलोभमोहमदमात्सर्यादिभिः सम्भावितानां अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्यासुरापानस्वर्णस्तेज गुरुतल्पगमन उद्भूतानां समरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रव्राजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रहवृक्षच्छेदधान्यरौप्यपरुस्तेज शूद्रप्रेष्यत्व अन्तहीनसख्यसुतत्यागदारविक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्व निष्ठुर भाषण क्षेत्र हरणादि आतताजित्व दोष परिहारार्थं दत्तापहरण प्रेष्यत्व विघातन परवञ्चन परनिन्दन परधन परदारापहरण मांसादि निषिद्ध भक्षण निमित्तानां कारहस्त्य पंचमहायज्ञादि अकर्ण निमित्तानां महापातकानां अतिपातकानां उपपातकानां समपातकानां संकलीकरणानां विलीनीकरणानां अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जागृतः सकृत्कृतानां अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानां एवं नवानां नवविधानां बहुविधानां सर्वेषां पापानाम् अपनोदनार्थं महादेवादीनां प्रसारसिद्ध्यर्थम् आदित्यात्मक श्रीरुद्र प्रसारसिद्ध्यर्थं शरीरे वर्तमानवर्तिष्यमाण समस्तरोगपीठपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसारसिद्ध्यर्थं प्रसादेन करिष्यमाण कर्मणः अतिशयफलसिद्ध्यर्थं प्रयकृत क्रियमाण करिष्यमाण सकल मंत्रतंत्र यंत्रौषधविषचूर्ण प्रयोग कृत्याजनित सकल उपद्रवशान्त्यर्थम् आध्यात्मिक आदिदैविक आदिभौतिक
नवदवजनिततापत्रयनिवृत्त्यर्थं गृहे वसतान् विपदान् चतुष्पदान् च नैरोग्यशताजुष्टसिद्ध्यर्थं पुत्रपौत्रधनधान्यतेजो लक्ष्म्यादि सकलसम्पत्समृद्ध्यर्थम् श्रीबसवेश्वरक्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थं श्रीबसवेश्वरक्षेत्रे संकल्पित जीर्णोद्धारकार्यः निर्विघ्नेन प्रतिमाप्त्यर्थं श्रीबसवेश्वरस्य पूर्ण अनुग्रह प्रसारसिद्ध्यर्थं श्रीपरमेश्वरप्रीत्यर्थम् अतिरुद्रमहाजागमः प्रायश्चित्तमङ्गलशिवाराधनं च अक्षरकोटीजपदज्ञाराधनं कर्म करिष्ये ॐ निर्विघ्नेन प्रतिमाप्त्यर्थं गणपति प्रार्थनं करिष्ये ॐ भद्रं कर्णे विष्णुयावदेवाः भद्रं पश्येमाक्षभिर्जरत्राः स्थिरैरङ्गैः स्पष्टवागुंस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु महागणपतये नमः प्रार्थनां समर्पयामि ओम नमो निवाहवेसे अन्ये दिशान्तप्रजैर्मोर्मोक्षेभ्यो हरिकेशेभ्यो प्रभुनामृतैर्मोर्मस्सुन्दराज ऋषिपते पठिनां ओर्मोर्मो उदाहृत्याधेनादामृतैर्मोर्मो हरिकेशाजोपविजयविष्टादामृतैर्मोर्मो भवस्य हेत्ते जगदामृतैर्मोर्मो रुद्राजातताविदेक्षेत्रादामृतैर्मोर्मो श्रुताजाहञ्चागमनादामृतैर्मोर्मो रोहिताजस्तप्रजय वृक्षाणामृतैर्मोर्मो मन्त्रिणे पाणिनानिकक्षाणामृतैर्मोर्मो मन्त्रे वारिवस्त्रायुधैरमृतैर्मोर्म उच्चैर्घोषाजात्मजते पत्तीनां हृदैर्मोर्म स्नवीतान्धां पददैर्मः नमः सहमानादिनीनां कपुभाय निषङ्गिणे अस्तेनान् अमृतैर्मोर्मो निषङ्गिण ईशो धीमते रक्तनान् अमृतैर्मोर्मो वञ्चतैर्मृन्दस्तादूरां हृदैर्मोर्मो चैतवे परिचरायारण्यान् अमृतैर्मोर्मस्य काविष्ठोदिकादिमुद्धो विश्रामृतैर्मोर्मो शिवभ्यो नक्तञ्जलभ्यस्तगन्तान् अमृतैर्मोर्म उष्णीषे गिरिराजकुलञ्चान् अमृतैर्मोर्म इषवद्भ्योदन्नादिभ्यस्तमोर्मोर्म आतन्नानेभ्यः प्रतिदधानेभ्यश्च भोर्मोर्म आजच्छद्भ्यो विदद्भ्यस्तमोर्मोर्मोऽस्यद्भ्यो इत्यद्भ्यस्तमोर्मोर्म आसीनेभ्यश्च भोर्मोर्म सुभद्भ्योजाभ्यश्च ओ नमो नमस्तिष्ठद्भ्यो जावद्भ्यस्तमोर्मोर्म सभाभ्यस्तभोर्मोर्म अश्वेभ्योऽस्तपरिभ्यस्तमोर्मः नम आव्यादिनेभ्यो हिन्देभ्यस्तमोर्मोर्म गुणाभ्यस्तमदेभ्यस्तमोर्मोर्म क्षेभ्योक्तपरिभ्यस्तमोर्मोर्म तातेभ्यो प्रातपदिभ्यस्तमोर्मोर्म गणेभ्यो गणपतिभ्यस्तमोर्मोर्म रूपेभ्यो स्वरूपेभ्यश्च ओ नमो नमःभ्यस्तमोर्मोर्मोर्भ्योभ्यश्च ओ नमो नमो रथेभ्यो रथपदिभ्यस्तमोर्मोर्मस्तेनाभ्यस्तेनाभ्यश्च ओ नमो नमः क्षत्रभ्यस्सङ्ग्रहेतृभ्यस्तमोर्मोर्मस्तक्षभ्यो रथकारेभ्यस्तमोर्मोर्म कुलारेभ्यः कर्मारेभ्यस्तमोर्मोर्मपुञ्जिष्टेभ्यो इषादेभ्यस्तमोर्मोर्म ईशदृभ्यो धन्वकृभ्यस्तमोर्मोर्म वेदभ्यस्तमोर्मः नमो नमस्तोमाय रुद्राय नमस्ताम्राय दावनाय नमः सिंहाय भगवते नमोग्राय भीमाय नमोग्रे विधाय दूरे विधाय नमो हन्यसे नमो क्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे नमः शंकराय अजस्कराय नमः शिवाय शिवतराय नमस्तीर्थ्याय कूल्याय नमः भार्याय भार्याय नमः पुत्रनाय पौत्रनाय नमः आदार्याय आद्याय नमः शिष्याय हेन्याय नमः सिगत्याय प्रवाह्याय नम इरण्याय प्रपथ्याय नमः किंशलाचक्षणाय नमः कवर्धने पुलस्ते च नमो गोष्ठ्याय गृह्याय नमस्तल्प्याय गेह्याय नमः काट्याय गह्वरेष्ठाय नमो हृदयाय निवेष्ठ्याय नमः पाकुंसव्याय रदस्याय नमः शुष्क्याय हरित्याय नमो लोप्याय लोप्याय नमो ओव्याय
ओम ज्ञान नमः परज्ञान पर्णशद्यान नमो गुणमाणान विघ्नते नमः आखिरते च प्रक्षिदते च नमो किरिकेभ्यो देवानागमसजेभ्यो नमो क्षीणकेभ्यो नमो चिन्मुत्केभ्यो नमः आनघतेभ्यो नमः आमीमुत्केभ्यः ओम शांति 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 ओम सहस्राणि सहस्रनामाकुपोस्तव हेरजः तासामीशानो भगवः प्राचीनामुखाकृति तम सदा शुरुद्रारम्भोद्भवस्वरोम् आवाहयामि आवाहित सम्प्रदा शुरुद्रार्मः ध्यानं समर्पयामि आवाहनं समर्पयामि पात्रं समर्पयामि अर्घ्यं समर्पयामि आत्मनीयं समर्पयामि स्नानं करिष्ये ओम नमो भगवते रुद्राय हरिः ओम नमस्ते रुद्रमन्यभूतये नमः नमस्ते सुधन्वने बाहुभ्यां नमः यात एष शिवतमादिवं बभूवते नमः शिवाशरभ्यः जातवतजानोत्पुनया याते रुद्रशिवातोर्होरापापकाशिनी सजानस्तनवासन्तवजागृहन्ताभिनाकरेः यामिषुं गृहन्तहस्ते बृहत्तवे शिवाङ्गिरिप्रदाङ्गुरुमाहिकं श्रेष्ठसञ्जगत् शिवे रजतात्वाग्रेशाच्छावदामसि यथा रस्त्रमजगदयक्ष्मकं सुमनासत अध्यबोधोषवक्ता प्रथमोदेव्यो जग अहेगस्तर्वान् भयन्तर्वाच्चदातसाङ्गः असौ यस्ताम्रो अरुणवदभ्रसङ्ग्रः ये ते मागं रुद्राभितो रिक्षुष्टिरा सहस्रो वै सागम्भेडयवः असौ योवसत्प्रतिनीलग्रीवोलोहितः उदयं गोपालशन्नदन्दहार्यः उदयं विश्वाभूतारधरष्टोदयादिनः नमो अस्तु नीलग्रीवाय साक्षात् अथो जयस्रत्वा बहुन्देभ्यो नमः प्रमुञ्चन्वनस्वभयोरार्तिजोर्जां याष्टदेहस्तैषमपुराता भगवोप अवतत्यतमस्तकं सहस्राक्षुते सुते विशीर्यकल्याणां मुखादिमोरस्मरा भव विद्यन्तरस्वर्जनोल्लोपालभागं अनेकं स्तेजव आभुरस्त्रिसङ्गते याते हेतर्मेधिष्टमस्ते भूवते नमः यास्मान विष्णुतस्त्वमलक्ष्मणावृद्भुजा नमस्ते स्वादिधा जानादाय दुष्टमे वाभ्यासुते नमो बाहुभ्यान्तवलन्दरे परितेतनो हेतस्मान्मृणाक्तो विष्णुः अथो ज ईश्वरिस्तभारेऽस्मिन्निषेहितं शम्भवे नमः नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकाराय कालाग्निरुद्राय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवेते अन्ये दिशान्तमृते नमो नमोक्षेभ्यो हरिकेशेभ्यः प्रचोदामृते नमो नमः मृत्युञ्जयाय प्रसीददेवतीनामृते नमो नमः मभ्योजाय विद्याधरेणामृते नमो नमो हरिकेशाय मोहितने पुष्टानां प्रते नमो नमो भगवत्हेत्ते जगदमृते नमो नमो रुद्राजात्मने क्षेत्राणां पतये नमो नमः सूताजाहञ्जायमनानां प्रते नमो नमो रोहिताय सप्रदे वृक्षाणां प्रते नमो नमो मन्त्रणे प्राणदाक्षाणां प्रते नमो नमो मन्त्रणे वानिवस्करायोहृदयेनां प्रते नमो नमः श्रीर्भोजाजाक्रमजरतीनां पतये नमो नमः नवीताजिधां प्रते नमः नमः सहमानाय व्याधनाव्याधिनीनां प्रते नमो नमः कुभाय निषङ्गिने स्तेनानां प्रते नमो नमः निषङ्गिन इषुदेवस्कराणां प्रते नमो नमः मन्त्रेवर्णस्नाजूनां प्रते नमो नमः चेरवे परिचराजारण्यानां प्रते नमो नमः सकाविद्भौदिकाग्निभौवृक्षणां प्रते नमो नमः शिवद्भ्यो नक्षत्रञ्जरध्वपन्तानां प्रते नमो नमः स्नेहिणे गिरिचराजकविञ्चानां प्रते नमो नमः इषवद्भ्योदन्ताविद्भ्यश्च नमो नमः आनन्दानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आजच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमः अस्यद्भ्यो विद्युद्भ्यश्च वो नमो नमः आसीनेभ्यश्च दानेभ्यश्च वो नमो नमः सुपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो तावद्भ्यश्च वो नमो नमः समाभ्यश्च वो नमो नमः अश्वेभ्यो शुभदिभ्यश्च वो नमः नमः आव्याधिनेभ्यो इन्द्रेभ्यश्च वो नमो नमः गुणाभ्यश्च कमलेभ्यश्च वो नमो नमः क्षेभ्यो शुभदिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपदिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः रूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्भ्याक्षलगेभ्यश्च वो नमो नमः ऋषिभ्योऽर्थेभ्यश्च वो नमो नमः ऋषेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमः पक्षभ्यो रथकारेभ्यश्च वो नमो नमः प्राणेभ्यः कर्माणेभ्यश्च वो नमो नमः पुण्यश्चेभ्यो अरेभ्यश्च वो नमो नमः ईशोकरभ्यो जन्मकृभ्यश्च वो नमो नमः मृगभ्यश्च हरिभ्यश्च वो नमो नमः स्वभ्यश्च वरिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च नमः शुभदये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्तकेनाय नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिवकृष्णाय नमो गीरुत्तमाय च नमो अहृत्वाय च वामनाय च नमो हरेर्वर्षीयसे च नमो वृद्धाय च संवर्धने च नमो प्रियाय च प्रथमाय च नमः आश्रयजादिनाय च नमः शीघ्रजाय च श्रीभ्याय च नमः ऊर्जाय च स्पन्याय च नमः श्रोत्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरदाय च नमो बुद्धिमाय च नमो ज्ञानाय च बुद्धियाय च नमः सौभ्याय च प्रतिवर्याय च नमो याम्याय च क्षेम्याय च नमः पूर्वज्ञाय च खल्याय च नमः श्लोक्याय च नमः साम्याय च नमो ज्ञाय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आश्रयाय च दासमथाय च नमः शूराय च दावहिन्द्रे च नमो विनेन पुरोहिते च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च
नमो दुन्दुभ्यां नमो कृष्णवेद प्रवृषाय नमो दूताय प्रहिताय नमो गणेश नमस्ते कृष्णेद वेदागुणे नमस्वायुधाय सुधन्वने नमः श्रुत्याय नमस्याय नमः कात्याय नमः नमः सूर्याय सरस्याय नमो नात्याय वैशन्ताय नमः कूप्याय नमस्याय नमो वृचाय नमः वृषाय नमो मेघ्याय विद्युत्याय नमः ईध्याय नमो वात्याय नमः नमो वास्तव्याय नमः सुभाय नमः सोमाय रुद्राय नमः ताम्राय रुणाय नमः शृंगाय नमः शुभपदे नमो ग्राय भीमाय नमो ग्रे वधाय दूरे वधाय नमो ग्रे दहनीय नमो भ्यो हरिकेशभ्यो नमस्ताराय नमः शंभवे नमः जोभवे नमः शंकराय मयस्कराय नमः शिवाय शिवतराय नमः तीर्थाय कूल्याय नमः पार्याय भार्याय नमः सुवर्णाय रोत्रणाय नमः आचार्याय नाद्याय नमः शुष्काय धेन्याय नमः सुगत्याय प्रवाह्याय नमः इरण्याय प्रवत्याय नमः किंशिलाय दक्षिणाय नमः कवर्धने नमस्ते नमः गोष्ठ्याय दृष्ट्याय नमः सत्याय केष्ट्याय नमः कात्याय कट्परेष्ठाय नमो अकृतयाय विदेष्ट्याय नमः पाकं सत्याय रस्याय नमः शुष्याय हरित्याय नमो लोक्याय नमो लुप्याय नमः ऊर्जाय सोर्म्याय नमः पर्याय नमः नमो भगवानाय विघ्ने नमः आख्यतेत रक्षितते नमो किरिकेभ्यो देवान् अगमहदेभ्यो नमो क्षीणकेभ्यो नमो विचिन्मुखेभ्यो नमः आनिरसेभ्यो नमः आमीयकेभ्यः द्रापे अन्धरत्वरेतन्नीललोहिता येषां पुरुषाणाम् येषां पशूनाम् अभेत्मारोमो येषां किञ्चिदामोद याते रुद्रशिवात्मो शिवा वेदति शिवारुद्रस्य वेदति ददामवदीवसे इमागुं रुद्राय रसयुक्तने क्षिरद्वीराज प्रभरामहे वशं यथा नश्यमसद्युगरे तदुत्तरे विष्णुं सङ्ग्रामे स्पन्दनातुरं ऋणानोर्त्रोतनोमेत्कक्षिरद्वीराय नमसा विधेवते यच्छन्ददोषमनुराजते विधातुदश्यामृतवर्धप्रणीतौ मानो महान्तपदमानो भगम्मानक्षन्तपदमार्क्षितं मानो बुधेश्वरम्बोधमातं प्रजामानस्तनमोर्धरीरिणः मानस्तोकेतन जयमान आयुषिमानोपोषमानश्वेतरीरिणः वीरान्मानोरुद्रभाविदोधेरविष्कुन्दो नमसा विधेवते आरात्ये गोघ्नपदपूर्वघ्ने क्षरद्वीराजहितमस्तेदेस्तु रक्षाचालो अधिजते प्रोक्ष्यदादर्शनमच्छत्पुनः सुहिष्वरङ्गर्तुञ्जवानं मृगन्नभीमुग्रं मृणाचरित्रे दस्वारोद्यन्ते अस्मयोन्तेनाः हरिणोरुद्रस्य हेतृपणक्वरिते शत्रुदम्बरघायोः अवस्थिता भगवद्भस्तनश्वेतश्लोकाय सरजाय वलय नीरुष्वशिपदवशिवोर्स्वनाभव परमे वृक्ष आजसन्निधान आदर्विनाकहि विकिरीटविलोहित नमस्ते स्वभगवः यास्ते सहस्रगं हेतजोद्यमस्मन्निर्बन्धाः सहस्राणि सहस्रनावाकुमोऽस्त्वहेतजः सहस्राणीशानो भगवत्प्राचीनावकाकृति सहस्राणि सहस्रशो ये वृत्तानि भूम्यां तेषाकं सहस्रजोजने विद्वाग्मधे अस्मिन् महच्चरणवे अन्तरिक्षे भवाधि नीलग्रीवाशतिकण्ठा अश्ववाधाक्षमात्राः नीलग्रीवाशतिकण्ठायुगमुद्रापश्रिताः ये वृक्षेषु पुञ्जरा नीलग्रीवाविलोकिताः ये भूतानामतिप्रजोभिषेकासक्कवर्तिनः ये अन्येषु युज्यन्ति पात्रेषु रोचनानि ये तथाम्बतिरक्षिणैनपराजितः ये तीर्थानि प्रदरन्तभिगान्तोर्षङ्गिणः य एतान्तश्च भूयागुंसश्च दिशोर्द्राविस्थिरे तेषाकं सहस्रजोदने धन्वाग्मसि नमोर्द्रेभ्यो जय पृथिव्याञ्जे अन्तरिक्षे जय दिव्येषान्तो परिषविषवस्तेभ्यो दश प्राचे दश दक्षिणा दश प्रदेशोदीर्घोर्द्रास्तेभ्यो नमस्ते नो विभजन्तेजं विष्णोदत्तम ओदम्भैरधामि हर नमः पार्वतीपतये हर हर महादेव त्र्यम्बकं यदामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकदेवबन्धनान् मृत्योर्मुखीरावृतात् एते सहस्रमिदं पाशामृत्योवर्त्याजन्तवे तान् यज्ञस्वानिनासर्वान् वदामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ओं नमो भगवते रुद्राय मृत्युमे मृत्युमे पाहि सदाशिवो ओं शांति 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 महाभिषेकस्नानं समर्पयामि वस्त्राणिपीठसापसाथेजमो रक्षग्रामन्तोसर्गाः अवातिरतकृतार्विश्वाहारतेन मित्रावरुणास्तेथे वस्त्रयज्ञोऽप्यामि यज्ञोपवीतं परमं पवित्रं प्रजापतिर्यत्सारं पुरस्तात् आयुष्यमग्रं मदं शुभ्रं यज्ञोपवीतं परमस्तुतैरः यज्ञोपवीतार्थे पुष्पाक्षरां समर्पयामि गन्धद्वारान्दुरादृशान्तिपुष्टाङ्गृहिणीम् ईश्वरीकं सर्वभूतानां तामिहोमक्ष्यं गन्धान् धारयामि अर्चत प्रार्चत प्रजमेधासो वर्चनार्चन्तपत्रिका उदपुरन्नधृष्णर्चना अक्षरान् समर्पयामि आजनेते परायणे दूर्वारोहन्तु पुष्पणेः सदाश्च पुण्डरीकाणि रुद्रस्य गृहा इमे पुष्पाणि च समर्पयामि नवभुजाङ्गृष्ये ओम अमाजीर्मा ज्येष्ठाजीर्मा रौद्रीर्मा कालीर्मा क्रवेर्नीर्मा प्रणवेर्नीर्मा बलप्रभथिन्निमनोन्मन्नीर्मा नवशक्तिपूजां समर्पयामि ओं नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगवद्मपीठात्मने नमः सुवर्णपीठं कल्पयामि स्वात्मसमस्तपदं शुद्धं तामद्य परमेश्वर अरण्यामि वाह्याशम् ऊर्जावाभाह्याम्यहम्
ओम भूर्भुवस्वरों सशक्तिसाङ्गसायुधवाहन सपरिवार सर्वालंकार भूषित श्री सांसदाशिवोत्तरे नमः भूर्भुवस्वरों आवाहयामि आवाहितो भव संस्थापितो भव सन्निहितो भव सन्निरुद्धो भव अवन्दितो भव अमृतेक्नो भव व्याप्तो भव सुप्रसन्नवरदो भवाक्रमस्वास अन्नित्यं गुरु ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो प्रचोदयात् इदवर्गवर्घ्यं वामदेवऋषि पङ्कजदासदाचवर्द्रोदेवता बिभ्रद्दोर्भिकुठारमृगम भजप्रो सुप्रसन्नो महेशः नानालङ्कारदीप्तं सरसिजनिलयो व्याघ्रधर्मात्मनासाः ध्येयो मुक्तापरागामृतरसकलिता त्रिप्लवः पञ्चवक्त्रः यक्षः कोटिरकोटिघटिततुनरोच्चकरोत्तुङ्गमौलिः लं पृथिव्यात्मनेर्मगन्धमुप्यामि आकाशात्मनेर्म पुष्पमुप्यामि वायुवात्मने महाधूपमुप्यामि नमोदात्मने नमः नैवेद्यमुप्यामि सोमात्मने ताम्बूलं समर्पयामि गन्धार्पितोपचारे सम्पूज्य सकलाराधनैस्वर्चितमस्तु द्वादशनापूजां करिष्ये महादेवार्महेश्वराय शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासने नमः कामाङ्गनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीव्रते नमः रुद्राय नमः शिवाय नमः द्वादशनापूजां समर्पयामि महागणाधीश्वराय नमः साम्प्रदायमूर्तये नमः ध्यानं समर्पयामि आवाहनं समर्पयामि पात्रं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं समर्पयामि वस्त्रं समर्पयामि उपवीतं समर्पयामि आवरणं समर्पयामि गन्धपुष्पाक्षतां समर्पयामि धूपमाघ्रापयामि वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आग्नेयस्रवदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि साध्यं त्रिवक्त्रसंयुक्तं वन्धिता योजितं मया दीपं ग्रहाणदेवेश त्रिलोक्यविनापः बुद्धिस्नाथवेदो वक्तिर्निरधर्मः वशोगक्षमावह जीवनं च दिशो दिश दीपं दर्शयामि नैवेद्यार्थे विश्वामित्र ऋषिः गायत्री छन्दस्विदानेवता तत्सवितुर्वरेण्यं भर्गो देवश्रीमहेति यो यो न प्रवर्यात् ठम् अमृते भव सत्यं प्रतेन परिषिञ्चामि महागणाधीश्वर श्री श्री अमृताशुद्धानैवेद्यार्थिनं अणिहेर्गण्डं कदलीफलं च महानैवेद्यं निवेदयामि तत्सदमृतमस्तु अमृतो भस्मपति स्वाहा ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम ज्ञानाय स्वाहा ओम दानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे स्वाहा कृपयावरेर्हितामध्यमध्यमतमान्यं समर्पयामि महागणाधीश्वराय नमः श्री अमृताशुरुद्राय नमः समर्पित नारिकेलखण्डं च कदलीफलं च महानैवेद्यं विसर्जयामि तृप्तिरस्तु अधिक पुण्यफल प्राप्त्यर्थे वेदोक्तकर्पूर मंगलनीराजने विनियोगः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वामिभवत्वाय नमः वामदेवाय नमो नमो रुद्रा नमस्काराय भक्तवेदाय संवत्सरमेवावृन्धे मंगलनीराजदिवन्दर्शयामि रक्षां धारयामि ओम गणानां त्वा गणपतिगुं भवामहे कविं कवीनामुपमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः श्रीविघ्नेश्वराय नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः यो वेदादो स्वरः प्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रगतिरेतस्याय परस्य महेश्वरः मन्त्रपुष्पाञ्जलिं समर्पयामि
यानि कानि च पापानि सर्वान्तर्गतानि च तानि तानि विनश्यन्ति प्रदक्षिण पदे पदे पापोऽहं पापकर्मात्मं पापात्मा पापसम्भवः राहि मां कृपया देवशरणागतवत्सल प्रदक्षिणनमस्कारात् सर्वोपचारपूजाः समर्पयामि पश्चात् प्रसन्नपूजां करिष्ये महादेवान् महेश्वरान् नमः शङ्करान् नमः वृषभध्वजाय नमः कृत्तिवासने नमः कामाङ्गनासनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः प्रसन्नपूजावृन्दार्घ्यं समर्पयामि सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय पारम्बोधराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतुः वेगणाध्यक्षाय भारतनगदानपाय नमः महागणपतये नमः प्रसन्नपूजावृन्दार्घ्यं समर्पयामि यस्य स्मृत्यादनामोक्त्या पूजाक्रियादिषु यूनं सम्पूर्णदान्यास्योऽन्ते समच्युतम् इतः पूर्वं प्राणबुद्धिदेहधर्माधिकारतः जाग्रत्स्वप्नसुषुप्त्यवस्थासु मनसा वाचा कर्मणास्ताभ्यां पद्भ्यामुदरेण यत्श्रुतं यत्कृतं यद्दत्तं यदुक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु अनेन मङ्गलशिवाराधनकर्मणा श्रीपरमेश्वरप्रीयतां तत्सद्ब्रह्मार्पणमस्तु स्वस्ति श्रद्धां मेधां यशप्रज्ञा विद्यां बुद्धिं श्रियं बलम् आयुष्यं तेजमारोग्यं देहि मे गणनायका देहि मे परमेश्वर प्रसीद प्रसादान् देहि सुप्रसादो अस्तु ॐ इडादे बहूर्मनुर्यज्जनेर्बृहस्पतिरुक्था वदानिषकं सृषद्विश्वे देवासु उक्तवातः पृथिवीमातर्मामाहिकं सैर्मधुपनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीन् देवेभ्यो वाचपुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभाजी पितरोर्वदन्तु ॐ शान्तिः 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 हरिः ॐ